ఓం నమో నారాయణ. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 100వ దశకం కేశాది పాదాంతర రూప వర్ణనము. అగ్రే పశ్యామి తేజో నిబిడతరకలాయావలీలోభనీయం పీయూషాప్లావితోహం తదను తదుదరే దివ్యకేశోరవేశం తారుణ్యారంభరమ్యం పరమసుఖరసాస్వాదరోమాञ्चिताङ्गैः आपीतं नारदाद्यैः विलसदुपनिषत्सुन्दरीमण्डलैश्च नीलाभं कुञ्चिताग्रं घनममलतरं संयतं चारुभङ्ग्या रत्नोतं साभिरामं वलयितमुदयच्चन्द्रकैः पिञ्छजालैः मन्दारस्रग्निवीतं तव पृथुकबरीभारमालोकयेऽहं स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च सुललितां फालबालेन्दुवीधिं हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलद्भ्रूविलासैः आनेलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुणकमलदलाकारमामुग्धतारं कारुण्यालोकलीलाशिशिरितभुवनं क्षिप्यतां मय्यनाथे तुङ्गोल्लासिनासं हरिमणिमुकुरप्रोलसद्गण्डपाळीव्यालोलत्कर्णपाशाञ्चितमकरमणिकुण्डलद्वन्द्वदीप्रम् उन्मीलद्दन्तपङ्क्तिस्फुरदरुणतरच्छाय बिम्बाधरान्तः प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवालेनोपातां वेणुनाळीं प्रसृतनखमयूखाङ्गुली सङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविकसद्रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीधिम् उत्सर्पत्कौस्तुभश्रीततिभिरुरुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यं सरलतरसमुद्धिप्रहारप्रतानं नानावर्णप्रसूनावलिकिसलयिनीं वन्यमालां विलोलल्लोलम्बां लम्बमानां मुरसि तव तथा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैः अतिशयविकसत्सौरभाकृष्टलोकं लीनानेकत्रिलोकी विततिमपि कृशां बिभ्रतां मध्यवल्लीं शक्रास्मन्यस्ततप्तोज्ज्वलकनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मिस्फुटमनिरशना किङ्किणीमण्डितं त्वाम् ऊरू चारुतवोरु घनमशृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तान्यसनधृतसमस्थार्थपालीसमुद्गं छायं जानुद्वयं च क्रमपृथुलमनोज्ञे च जङ्घे निषेवे मञ्जीरं मञ्जनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत् प्रणतजनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नखरहिमकरज्योत्स्नया चाश्रितानां शान्तापध्वान्तहन्त्रीं
ततिमनुकलये मङ्गलामङ्गुलीनां योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाधते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथक्षमेधाः स्तोत्रं चैतत्सहस्रोत्तरम् अधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यं द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यं द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम् इदमिह कुरुताम् आयुरारोग्यसौख्यम् इदमिह कुरुताम् आयुरारोग्यसौख्यम् इदमिह कुरुताम् आयुरारोग्यसौख्यम् सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानां गुरुपवनपुरे हन्त भाग्यं जनानां नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायणरूपमव्ययम् नारायण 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 स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यत्सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। ओम अच्युताय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव। नारायण नमोऽस्तुते। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे हरे, हरे राम राम రామ హరే హరే. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 100వ దశకమైన భగవంతుని దివ్య మంగళ స్వరూప వర్ణనము అను 100వ దశకం సమాప్తం. జై శ్రీకృష్ణ, జై గోవింద, జై గురువాయూరప్ప, జై శ్రీరామ్. ఓం నమో నారాయణ.